ऋषय ऊचु समन्त पञ्चकमिति यदुक्तं सूत नन्दन एतत् सर्वं यथा न्यायं श्रोतुमिच्छामहे वयम्। सूत उवाच शुश्रूषा यदि वो विप्रा ब्रुवतश्च कथा शुभा समन्त पञ्चकाख्यञ्च श्रोतुमर्हथ सत्तमा। त्रेता द्वापरयोः सन्धौ रामः शस्त्रभृतां वरः असकृत् पार्थिवं शत्रं जघानामर्षचोदितः स सर्वं क्षत्रमुत्साद्य स स्ववीर्येण न लद्युतिः। समन्तपञ्चके पञ्च चकार रुधिरहृदान् स तेषु रुधिराम्भस्सु हृदेषु क्रोधमूर्छित पितृन् सन्तर्पयामास। रुधिरेणेति न श्रुतम् अथ चेत्